श्रीमन्नारायणीयम् अथ सप्तमस्कन्धः चतुर्विंशदशकम् प्रह्लादचरिते श्रीनृसिंहाविर्भाववर्णनम्। हिरण्याक्षे पौत्री प्रवरवपुषा देवभवता हते शोकक्रोध ग्लपितधृतिरेतस्य सहजः। हिरण्यः प्रारम्भ कशिपुरमराराति सदसि प्रतिज्ञामातेने तव किल वधार्थं मुररीपो। विधातारं घोरं स खलु तपसि त्वानचिरतः पुरसाक्षात् कुर्वन् सुरनरमृगाद्यैर्निधनम्। वरं लब्ध्वा दृप्तो जगदिह भवन्नायकमिदम् परिक्षुन्दन्निन्द्राद् अहरत दिवं त्वामगणयन्। निहन्तुं त्वां भूय तव परमवाप्तस्य चरिपो बहिर्दृष्टेरन्तर्दधितहृदये सूक्ष्मवपुषा नदन्नुच्चैस्तत्राप्यखिल भुवनान्ते च मृगयन्। भियायातं मत्वा स खलु जितकाशी निववृते। ततोऽस्य प्रह्लादः समजनिसुतो गर्भवसतौ मुनेर्वीणापाणे रतिगतभव भक्तिमहिमा। स वै जात्या दैत्यः शिशुरपि समेत्य त्वयि रतिं गतस्वद्भक्तानां वरद परमोदाहरणताम्। सुरारीणां हास्यन् तव चरणदास्यन् निजसुते स दृष्ट्वा दृष्टात्मा गुरुभिरसि शिक्षचिरममुम्। गुरुप्रोक्तं चासौ इदमिदमभद्राय दृढमिति अपाकुर्वन् सर्वन् तव चरणभक्त्यैव ववृधे। अधीतेषु श्रेष्ठन् किमिति परिपृष्टे तथनये भवद्भक्त्यो वर्या अभिगदति पर्या कुलधृतिः। गुरुभ्यो रोषित्वा सहजमतिरस्येत्यभिविधन् वतोपायानस्मिन् व्यतनुत भवत्पादशरणे। सशूलैराविद्ध सुबहुमतितो दिग्गजगणैः महासर्पैर्दष्टोऽप्यनश नगराहारविधुतः। गिरीन्द्रावक्षिप्त्योऽपि अहः परमात्मन्नयि विभो त्वयि न्यस्तात्मत्वात् किमपि न निपीडामभजत। ततः शङ्काविष्टः स पुनरतिदुष्टोऽस्य जनको गुरुख्यातज्ञे किल वरुणपाशैस्तमरुणत्। गुरुश्चासान्निध्ये स पुनरनुगान् दैत्यतनयान् भवद्भक्तेस्तत्त्वं परममपि विज्ञानमशीषत्। पिता शृण्वन् बाल प्रखरमखिलं त्वस्तुतिपरं रुषान्दः प्राहैनं कुलहतक कस्ते बलमिति। बलं मे वैकुण्ठ स्तव च जगतां चापि सबलं स एव त्रैलोक्यं
सकलमिति धीरोऽयमगदीत् अरे क्वासौ क्वासौ सकल जगदात्मा हरिरिति प्रभिन्ते स्म स्तम्भं चलितकरवालो दितिसुतः अतः पश्चाद्विष्णो नहि वदितुमीशोऽस्मि सहसा कृपात्मन् विश्वात्मन् पवनपुरवासिं मृडय माम्। श्रीहरिये नमः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।